व्याख्या मुद्रां करसर सिजय पुस्तकं शंखचक्रे बिभ्रत भिन्न स्फटिक रुजरे पुंडरीके निषण अम्लान श्री रमृत विषदय रंशभ प्लावयन माम आविर्भूया दनघ महिमा मानसे वागधीश कृष्णाय वासुदेवाय हरये परमात्मने प्रणत क्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम इति आमुखपटले संबद्धा समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। पूर्वदिने द्रूपाय पादानम् इति सूत्रस्य संपूर्णो विचारः यद्यपि संजातः तथापि नागेश भट्टेन यह अपरोपि कश्चन विचार तत्र दत्तः यस्य सूत्रम कैयटेन उपात्तम तस्य विषये किंचित् विचारणीयं यद् वस्तु तत् अवशिष्टम् आसीत् इति कृत्वा तस्मिन् विषये किञ्चित् उच्यते। अत्र यद्यपि सर्वोपि विचारः सञ्जातः तथापि मेषो मेषा दप सर्पति अत्र एकस्य कर्तृत्व विवक्षा अपरस्य पादानत्व विवक्षा यदा तु मेषा अपसरतः इति प्रयोगः तदा अवध्यंतरम अपेक्षणीयम् एवं रूपेण अत्र कश्चन विचारः कैयटेन प्रदत्तः। अत्र प्रयोगद्वयम् एकः प्रयोगः परस्परान् मेषावपसरतः एकः प्रयोगः मेषौ अपसरतः इति प्रयोगद्वयम्। यत्र मेषौ अपसरतः तदा तत्र न काचित् प्रतिपत्तिः तत्र कश्चन अवधिः एवं भूतः वर्तते तस्मात् मेषौ अपसरतः अतः तत्र तु विचारः भवितुम् अर्हति। किन्तु यत्र परस्परान् मेषावपसरतः इति प्रयोगः तत्र किं करणीयं तत्र कीदृशः विचारः भवेत् इति विषये किञ्चित् चिन्तनमस्ति। अत्र सैव विचारः नागेशभट्टेन अत्र वाक्यपदीयकाररीत्या दर्शितः यदा तु मेषावपसरतः मेषावपसरतः इति विषये तत्र प्रयोगद्वयं सामान्येन मेषावपसरतः एतादृशः प्रयोगः अथवा परस्परात् मेषाव अपसरता इति अत्र यः प्रयोगः अत्र मेषाव अपसरतः इति दत्तः वर्तते तस्मिन् विषये कैयटः कथयति यदा तु मेषाव अपसरतः इति प्रयोगः तदा अवध्यन्तरम् अपेक्षणीयम् अत्र अर्थात् तत्र मेषः एव अवधि न भवति कस्यचित् अन्यस्य मेषस्य अपि तु कश्चन अन्यः कश्चन अवधिः भवति यस्मात् एतौ मेषौ अपसरतः इति व्याख्यातुकम्। एतस्य भिन्नं तात्पर्यं गृह्णाति नागेशः सः कथे यदा त्विति परस्परान् मेषावपसरतः इत्यत्र तु मेषान्तरक्रियापेक्षमवधित्वं पृथक् पृथक् मेषयोः स्वक्रियापेक्षं कर्तृत्वं च पृथक् पृथक् इति वाक्यपदीये प्रतिपादितम्। तत्र कीदृशं स्वरूपम् एतस्य स्यात् अयं विषयः यत्र कुत्रापि अपादानस्य विचारः वर्तते सर्वत्र अयं समागतः सिद्धान्तकौमुद्यामपि सामान्येन समागतः किन्तु शेखरे मनोरामायामपि अयं विषयः समागतः
एवमेव सुवर्थ निर्णय वैयाकरण भूषण सारे ग्रंथे मंजूषा ग्रंथे अयम विषय समागत है। सर्वत्र एतादृशः विचार तत्र जाता है। तत्र अवधेः लक्षणं किंचित तत्त्वं वर्तते वैयाकरण भूषण सारे विश्लेष हेतु क्रियानाश्रयत्वे सति विश्लेषाश्रयत्वं अवधित्वं यदि अवधेः लक्षणं तत्र दत्तं वर्तते। विश्लेष जनिका या क्रिया तत् क्रियानाश्रयत्वे सति विश्लेषाश्रयत्वं यत्र भवति सः अवधि कथ्यते। अत्र परस्परान्वेषावपसर्तः इत्यत्र कथम अवधित्वं स्यात्। अत्र परस्परात् उभयोः तत्र अपसरणं भवति तत्र बुद्धिकृत स्वरूपं दातुं शक्यते। यतोहि यदा मेषयोः मध्ये युद्धं भवति तदा एतादृशी स्थितिर्भवति यत् उभौ अपि मेषौ धावन्तौ परस्परं तत्र शिरःप्रहारं कुरुतः अनन्तरं तयोः अपसरणं भवति इति प्रायः दृश्यते यत्र मेषानां संस्थितिः। अत्र प्रथममेषः द्वितीयमेषः प्रथममेषापसरणे द्वितीयः मेषः अवधि भवति एवं द्वितीयमेषस्य अपसरणे प्रथमः मेषः अवधि भवति इति बुद्धिकृतम् अवधित्वम् आदाय परस्परान् मेषापसरतः इति नियमः भवति। एतस्मिन् विषये नागेशः किं कथयति किञ्च मेष पदोपात्तयोरेव क्रियाश्रयत्वं परस्पर पदोपात्तयोः विभागाश्रयत्वं अत्र परस्परन्वेषावसरतः अत्र मेषपदवाच्यता परस्परपदादपि भवति मेषपदादपि भवति। तो अत्र मेषपदोपात्तयोः उभयोः विश्लेषहेतुक्रियाश्रयत्वात् अत्र कर्तृत्वं भवति अतः मेषौ इति भवति। परस्पर पदवाच्यौ यौ मेषौ तत्र परस्पर पदोपात्तयोः विभागाश्रयत्वं भवति विभागाश्रयत्वात् तत्र अवधित्वं तिष्ठति अतः न कश्चन दोषः यथा अस्माभिः पूर्वमुक्तं प्रथम मेषमादाय द्वितीयस्य मेषस्य अपसरतः प्रथममेषः तत्र अवधि भवति परस्पदवाच्यत्वात् अतः तत्र अपादानसंज्ञतस्य भवति। एवमेव द्वितीयमेषात् प्रथममेषापसरणे परस्परपदवाच्यः यः द्वितीयमेषः सः अवधि भवति अतः परस्परपदवाच्ययोः उभयोः मेषयोः सत्त्वात् परस्परपदे एव अवधित्वं तिष्ठति विश्लेषाश्रयत्वात् फलतः परस्परात् इति तत्र अपादानसंज्ञा परस्परशब्दस्य भवति पञ्चविभक्तिश्च जायते इति तात्पर्यम्। अन्यथा वस्तुतस्तदाश्रयक्रियाभेदेऽपि धातुना विभागद्वयस्य तज्जनक्रियाद्वयस्य निवृत्तभेदस्यैव उपादानात् परतत् केवलं कर्तृत्वमेव स्यात् अनयोः अपादानत्वं कथमपि न भवितुमर्हेत् इति तात्पर्यम्। एवमेव आत्मना आत्मानम् आत्मना जानाति इति प्रयोगः वर्तते आत्मना आत्मानं जानाति इति प्रयोगविषयेऽपि तथैव वर्तते। अत्र अन्तःकरणित्युपाधिना भेदस्यैव शब्दरूपोपाधिकृतभेदस्य अत्रापि सत्त्वात् एवं विचारः जायते अस्मन्मते शब्दानुबिद्धार्थस्यैव भानात् अत्र भानं किं मौकस्य भवति शब्दार्थानुबिद्धस्यैव अर्थस्य भानम् अत्र भवति। अतैव अत्र कारिकायां मेषान्तरक्रियापेक्षम् अवधित्वं पृथक् पृथक् इति दत्तं वर्तते अवधित्वम् इति दत्तं वर्तते। कस्य अवधित्वं भवति
परस्पर पदोपात्तयोः मेषयोः एव अवधित्वं भवति अत्र इत्थम अत्र कर्तृत्वं कस्य भवति मेष पदोपात्तयोः मेषयोः कर्तृत्वं भवति अतः मेषौ परस्परात् मेषौ अपसृतः इति प्रयोगः तत्र जायते एवं भूता एव विचारः तत्र अत्र नागेश भट्टेन विहितः तथैव वैयाकरण भूषण सारे कौंड भट्टेन विहितः शेखरे पी एतादृशः विचारः नागेश भट्टेन समागत तत्र विहितः तत्र तादृशः विचार तत्र समागतः अधुना तत्र प्रयोगः वर्तते सूत्रं वर्तते भीत्रार्थानां भय हेतु अत्र सूत्रस्य तात्पर्यं स्पष्टमेव वर्तते तत्र भयार्थकः यः धातुः त्राणार्थकः यः धातुः तेषां धातूनां प्रयोगविषये यः भयहेतुः भवति तस्य कारकस्य अपादानसंज्ञा भवति अतएव काशिकाकारः एतस्य अर्थं प्रस्तौति विवेत्यर्थानां त्रायत्यर्थानां च धातूनां प्रयोगे भयहेतु यः तत्कारकम् अपादानसंज्ञं भवति चौरभ्यो विभेति चौरेभ्य उद्विजते त्रायत्यर्थानां चौरेभ्य त्रायते चौरेभ्य रक्षति भयहेतु इति किम् अरण्ये विभेति अरण्ये त्रायते एवं रूपेण अत्र विचारः सञ्जातः भाष्यकारः एतस्य विषये किं व्याख्यातुं वाञ्छति वस्तुतः किमस्ति भाष्यकार्यदृष्ट्या ध्रुवोपायपादानम् इत्येव सूत्रं तत्र अपादानसंज्ञा बोधकं वर्तते अन्यानि यानि सूत्राणि भीतरार्थानां भयहेतुः पराजय रसोढः वारणार्थानां विप्सितः इत्यादीनि यानि सूत्राणि सन्ति तानि सर्वाणि ध्रुवोपायपादानम् इति सूत्रस्य प्रपञ्चानि सन्ति अत एव भाष्यकारः तत्र ध्रुवोपायपादानम् इति सूत्रेणैव एतैः सूत्रैः सम्प्राप्ताः ये प्रयोगाः सर्वान् प्रयोगान् ध्रुवोपायपादानम् इति सूत्रेणैव सिद्धिं विदधाति भीतरार्थानां भयहेतुः इत्यादि सूत्राणां च प्रत्याख्यानं विदधाति भाष्यकारः अत्र एतेषां प्रत्याख्यानं भवति न वा भवति कथं भवति इति विषयः अद्य विचारितः स्यात् अधुना एतस्मिन् विषये पूर्वम् उच्यते यत् भीत्रार्थानां भयहेतु इति विषये कीदृशः विचारः भाष्यकारेण अत्र विहितो वर्तते अत्र भाष्यकारः कथयति अयं योगः शक्यः अवक्तुम् अर्थात् एतत् सूत्रस्य प्रत्याख्यानवैवरम् कथम् एतस्य योगस्य अवक्तुं शक्यः भाष्यकारः कथयति कथं मृकेभ्यो विभेति दस्युभ्यो विभेति चौरेभ्यः विभेति चौरेभ्यः त्रायते दस्युभ्यस्त्रायते इति प्रयोगः भवति अत्र भयार्थकः धातुः विभेति त्राणार्थकः धातुः त्रायते इति त्रयिपालने इवि भये इति धातु वर्तते अत्र भयं नाम किम् भयति शब्दस्य कः अर्थः भयति शब्दस्य अर्थः भवति आकुली भावः यदा भयं भवति तदा जनाः तत्र व्याकुलाः भवन्ति आकुली भावः वर्तते त्राणमित्यस्य कः अर्थः अनर्थप्रतिघातः प्राप्तस्य अनर्थस्य प्रतिघातः एव त्राणं वर्तते तो अत्र
वस्तुतः मुख्य अपाय नास्ति। मुख्य से अपाय से अभाव अत्र भीतरार्थानां भयहेतु इति सूत्रेण अत्र भयहेतु यः वर्तते तस्य अपादान संज्ञा प्रकृति सूत्रेण विधीयते। तदर्थम एतत् सूत्रम् आवश्यकम्। फलतः एतत् सूत्रस्य प्रत्याख्यानम् न भवितुम् अर्हति इति आक्षेपस्य आशयः। अर्थात् यः एतत् सूत्रवादी अप्रत्याख्यानवादी इति वक्तुं शक्यते स इत्थं प्रतिपादयति। भाष्यकारः कथयति एवं नास्ति। ये तावत् ब्रकेभ्यो विभेति दश्युभ्यो विभेति। एतस्य किं तात्पर्यम्? एतस्मिन् विषये उच्यते य एष मनुष्यः प्रेक्षापूर्वकारी भवति स पश्यति यदि मां ब्रकाः पश्यन्ति ध्रुवो मे मृत्युः सबुद्ध्या संप्राप्य निवर्तते तत्र ध्रुवपाय अपादानम् इत्येव सिद्धम्। ये चौरेभ्यः त्रायते दशुभ्यः त्रायते इति य एष मनुष्यः प्रेक्षापूर्वकारी सुहृद् भवति स पश्यति यदि इमं चौराः पश्यन्ति ध्रुवम् अस्य बधबन्धनादि परिक्लेशाः इति सबुद्ध्या संप्राप्य निवर्तयति तत्र ध्रुवपायपादनम् इत्येव सिद्धं भित्रार्थानाम् इति। एवं रूपेण एतत् सूत्रस्य प्रत्याख्यानं सञ्जातम्। तात्पर्यं किं वर्तते एतस्य भाष्यग्रन्थस्य? प्रेक्षापूर्वकारी इति शब्दस्य कः अर्थः? पूर्वं तावत् विचारणीयम् अस्ति। कैयटः एतस्य शब्दस्य अर्थं वदति बुद्धिव्यवस्थित अत्रापायः अस्ति इति भावः। बुद्धिव्यवस्थितः अत्र अपायः। यद्यपि साक्षात् अपायः नास्ति किन्तु बुद्ध्या तत्र अपायः तत्र साध्यते। स एष मनुष्यः प्रेक्षापूर्वकारी भवति स पश्यति यदि मां ब्रकाः पश्यन्ति ध्रुवो मृत्युः स बुद्ध्या संप्राप्य बुद्ध्या तान् ब्रकान् संप्राप्य तेभ्यः निवर्तते। अतः अत्र ब्रकाः तत्र अवधिः भवति तस्य कृते। फलतः अत्र ध्रुपायपादानम् इति सूत्रेणैव अत्र तस्य अवधिभूतस्य ब्रकस्य या ब्रकवाचकशब्दस्य अत्र अपादानसंज्ञा ध्रुपायपादानम् इति सूत्रेणैव भविष्यति। भीतरार्थानां भयहेतु सूत्रस्य आवश्यकता नास्ति। एवमेव चौरेभ्यः त्रायते दशुभ्यः त्रायते इत्यत्रापि य एष मनुष्यः प्रेक्षापूर्वकारी सुहृद् भवति स पश्यति यदि इमं चौराः पश्यन्ति ध्रुवस्य बधं भवति बन्धनम् अभवतिम् अर्हति अनेके क्लेशाः तत्र उपस्थिताः भविष्यन्ति सबुद्ध्या संप्राप्य तं तस्मात् क्षेत्रात् निवर्तयति या दशुभ्यः निवर्तति तेषां समक्षं न गच्छति इति। अतः बुद्धिकृतम् अवधित्वम् अत्रापि भवति इति कृत्वा अत्र ध्रुपायपादानम् इति सूत्रेणैव तत्र अपादानसंज्ञा भवितुमर्हेत्। भीतरार्थानां भयहेति इति सूत्रस्य आवश्यकता नास्ति। एवं रीत्या भीतरार्थानां भयहेति इति सूत्रस्य प्रत्याख्यानं भगवता भाष्यकारेण विहितम्। अत्र किम् एतत् सूत्रम् आवश्यकं वा अनावश्यकं वा? एतस्य सूत्रस्य प्रत्याख्यानम् उचितं वा अनुचितं वा? यद्यपि तादृशी बुद्धिः अस्मासु नास्ति यद् भगवतः भाष्यकारस्य विषये किञ्चित् वक्तुम् अयं जनः शक्नुयात्। तथापि भाष्यकारः पूर्वमेव कथितवान्
यत वर्णे नाप्यनर्थके न भवितव्यम् किम् इयता सूत्र अनेन ज्ञायते यत एतस सूत्रस्य प्रत्याख्यानम् न कथमपि भवितुम् अर्हति। यद्यपि नागेश भट्टेन कथितम् यत सूत्राणां तत्र प्रयोजनद्वयम् किम् किम् प्रयोजनमस्ति। प्रथमं प्रयोजनं वर्तते तत्र साधुत्व विधानम्। अपरं प्रयोजनं वर्तते पारायणे अदृष्ट संप्राप्ति। तो तत्र प्रथमस्य प्रयोजनस्य अभावेपि द्वितीयस्य प्रयोजनस्य तत्र सत्वात् सर्वथा अनर्थकत्वम् एतेषां प्रत्याख्यात सूत्राणां न भवति। किन्तु अत्र विचारणीयमस्ति भगवता भाष्यकारस्य कथनस्य कः आशयः। यदा आशयः भगवता भाष्यकारस्य ज्ञायते तदा एतस्य सूत्रस्य प्रत्याख्यानं न भवितुम् अर्हति। कश्चाशयः भाष्यकारः कथयति य एव मनुष्यः प्रेक्षापूर्वकारी भवति स पश्येत् यदि मां मृकाः पश्यन्ति ध्रुव मृत्युरिति स बुद्ध्या संप्राप्य निवर्तते। अत्र बुद्ध्या संप्राप्य निवर्तते इत्यस्य किं तात्पर्यम्? अत्र तात्पर्यं किमस्ति? साक्षात् अवधित्वं नास्ति, बुद्धिकृतम् अवधित्वं वर्तते। साक्षात् अवधित्वं यत्र वर्तते तत्रैव ध्रुवापाय पादान सूत्रेण अपादान संज्ञा तस्य अवधिवाचकस्य भवति। यश्च बुद्ध्या तत्र अवधित्वं तस्य स्वीक्रियते तर्हि सः मुख्यः नास्ति, गौणः अवधि वर्तते। गौण मुख्य मुख्य कार्य संप्राप्ति इति नियमात् अत्र गौण विषये तत्सूत्र से प्रवृत्तिरेव न स्यात् ध्रुपायपादानमिति सूत्रस्य। फलतः तत्र भय हेतोः भयार्थक त्राणार्थक धातूनां प्रयोगे अपादान संज्ञा विधानाय एतत्सूत्रम् आवश्यकं भवति। अतएव अत्र नागेश भट्टः कथयति प्रत्याख्याने तु षष्ठ्या अनविधानात् निवृत्तिर्बोध्या, अर्थात प्रत्याख्यानं भवति चेत् तत्र षष्ठी स्यात्। तो षष्ठी अत्र न भविष्यति कथम्? अनविधानात् क्रियां प्रति जनकत्वेनैव विवक्षायाम् एषां संज्ञा। यदा क्रियां प्रति जनकत्वेन विवक्षा भवति तदैव एतेषां तत्र अपादानादि संज्ञाः भवन्ति। संबंधितेन विवक्षायाम् तत्र षष्ठ्यां इष्टापत्तिरे, यदा संबंधित वीक्षा भवति तदा षष्ठी व्यक्ति तत्र भवितुम् अर्हति। तर्हि एतानि सूत्राणि भित्तार्थानां भयोति इत्यादि इत्यादीनि यानि सन्ति तानि प्रपञ्चार्थानि अर्थात् स्पष्ट प्रतिपत्तये अत्र दत्तानि सन्ति। अतः स्पष्ट प्रतिपत्तये एतेषां सूत्राणां स्थितिं स्वीकरोति नागेश भट्टः, किन्तु अस्मभ्यम् एतन्न रोचते। अन्यथा तस्यैव विशिष्टं व्याख्यानं ध्रुपायदानि सूत्रस्य स्यात्, एतेषां सूत्राणां तत्र स्थितिरेव न भवेत्। पाणिनिस्तु पश्यति यत् गौणे अवधौ तत्र अपादान संज्ञा न भवितुम् अर्हति इति कृत्वा एतेषां सूत्राणां प्रणयनं भगवता भाष्यकारेण विहितम्। अनेन ज्ञायते यत् एतेषां सूत्राणां यत् प्रत्याख्यानस्य स्थितिर्भगवता भाष्यकारेण प्रतिपादिता तत्र गौणश्चेत् अवधिक केनचित् गृह्यते तदा इत्थं भवितुम् अर्हति। तथापि तत्र गौणे यदा तत्र मुख्यं लक्ष्यं प्राप्यते तदा गौणे तत्र सूत्रस्य लक्षणस्य प्रवृत्तिः न भवितुम् अर्हति इति कृत्वा एतत् सूत्रम् आवश्यकमेव इति स्वीकर्तुं शक्यते। एवमेव तत्र अन्यानि यानि सूत्राणि
तेषां विषयेपि तथैव वक्तव्यम्। अधुना अपरं सूत्रम् अस्माभिः उच्यते, पराजे रसोढः। एतस्य किं तात्पर्यं तावत् दत्तं वर्तते काशिकायां। काशिकायां स्थितिरस्ति पराजे रसोढः, परापूर्वस्य जयतेः प्रयोगः यः वर्तते तस्य प्रयोगो यः असोढः अर्थः, असोढार्थः सोढुं न शक्यते इत्तात्पर्यं तस्य। तादृशं यत् कारकं तत् अपादानसंज्ञं भवति, अर्थात् परापूर्वक जी धातोः प्रयोगे यः असह्यः अर्थः, कारकसंज्ञकः या कारकरूपः या कारकत्वेन अभिमतः, तस्य अपादानसंज्ञा भवति। अध्ययनात् पराजयते अशोढ इति किं, शत्रून् पराजयते, एव रूपेण अत्र विचारः सञ्जातः। अत्र हरदत्तः कथयति, अत्र धातुपाठगतस्य जी इत्येतावन् मात्रस्य अनुकरणम्, अते पराजेः इत्युक्तं वर्तते, अन्यथा पराजेः अत्र पराची इत्यस्य प्रातिपदिक संज्ञैव न स्यात्, कथं पराजेः इति वर्तते। तत्र अनुकरणमादाय पराजिः इति शब्दः भवति, न तु परापूर्वक जी धातुः भवति, अतः तत्र प्रातिपदिक संज्ञायां जातायां पराजेः इति अत्र प्रयोगः भवितुम् अर्हति। परापूर्वः जिः पराजिः इत्युत्तर तत्र परापूर्वा जिः इति पराजिः एव उत्तरपदलोपी समासः अत्र द्रष्टव्यः। प्रकृतिवत् अनुकरणं भवति इति अधातुरिति प्रातिपदिकसंज्ञायाः प्रतिषेधात् असुबन्तत्वात् समासः न प्राप्नोति इति तत्र प्रातिपदिकसंज्ञायाः प्रतिषेधात् असुबन्तत्वात् समासो न प्राप्नोति इति न अप्रतिषेधात् नायं प्रसज्य प्रतिषेधः धातोर्नेति किं तर्हि परिदाशय। अत्र धातुर् न परिदाशा वर्तते, यदन्यत् धातुरिति धातोर् न विधि इति न प्रतिषेध, एव अत्र तादृशः विचारः अत्र सञ्जातः। यतोहि तत्र एतस्मात् कश्चन भिन्नः विचारः तत्र अधिकं न विचार्यते, पुनः तत्र आगम्यते भाष्यग्रन्थे। पराजय रसोढः इत्यस्मिन् विषयेपि भाष्यकारः तथैव वक्ति, अयमपि योगः शक्यः अवक्तुम्। अत्र अर्थात् एतस्यापि सूत्रस्य आवश्यकता नास्ति। कथम् एतस्य सूत्रस्य ये प्रयोगाः तेषां सिद्धि भवितुमर्हति, यथा अध्ययनात् पराजयते, अत्र परापूर्वक जी धातुः तत्र अभिभवे अर्थे वर्तते, यथा शत्रु पराजयते, किंतु अत्र कीदृशे अर्थे वर्तते, अशोढार्थे, अशोढ ग्रहणात् अत्र न्यूनी भाव वृत्तिर गृह्यते अयम् धातुः। अध्ययनात् पराजयते इत्यस्य अर्थः भवति अध्येतुं ग्लायते इत्यर्थः, अध्ययन विषय तस्य ग्लानिर्जायते, अभिभवः नास्ति, ग्लानिर्भवति, अशोढत्वं वर्तते, अध्ययनं न सहते इत्यर्थः। तो अत्र अकर्मकत्वात् अत्र षष्ठ्याः प्राप्तिः भवति, तं प्रवाद्य पराजय रसोढः इति सूत्रेण अत्र असोढः असोढवाची शब्दः वर्तते तस्य अपादानसंज्ञा भवति। एतस्मिन् विषयेपि भाष्यकारः तत्र प्रतिपादयति, या एष मनुष्यः प्रेक्षापूर्वकारी भवति स पश्यति दुःखम् अध्ययनं दुर्धरं च गुरवश्च दुरुपचारः इति स बुद्ध्या सम्प्राप्य निवर्तते, तत्र धूमपाये अपादानम् इत्येव सिद्धं पराजयेन सोढायते। तात्पर्यं किम्, यथा पूर्वं वित्तार्थानां भयहेतु इति विषये भक्ता भाष्यकारेण प्रतिपादितं तथैव अत्रापि उच्यते, एष मनुष्यः प्रेक्षापूर्वकारी भवति, अर्थात् तत् बुद्धिव्यवस्थित
अत्र अपायः अत्र अपि वर्तते दुःखम् अध्ययनम् अर्थात् अध्ययन विषये तस्य सम्यक् प्रवृत्तिर्नास्ति स अध्ययनात् बिभेति इत्यर्थः तस्त न सहते अध्ययनम् कथं दुःखम् अध्ययनम् दुर्धरं च तत्र गुरोः यत् अधीते तस्य तत्र तस्य अधीतस्य विषयस्य धारणे असामर्थ्यं तस्य वर्तते गुरुवश्च दुरुपचारः तेषाम् उपचारः यः वर्तते अस्मत्कृते सः तत्र दुःखप्रदाता वर्तते अस्माद्धेतोः बुद्ध्या सम्प्राप्य तस्मात् अध्ययनात् निवर्तते अर्थात् बुद्धि परिकल्पित अवधित्वम् अत्र असोढ विषये वर्तते अतः अत्र अवधित्वं भवति असोढ विषये अवधित्वात् अत्र ध्रुपाय पादानम् इति सूत्रेण तस्य अपादानसंज्ञा भविष्यति तदर्थं पराजयरसोढ सूत्रम् आवश्यकं नास्ति एवं रीत्या एतस्यापि खण्डनम् अप्रत्याकरणं खण्डनं नहीं प्रत्याख्यानं विहितं भगवता भाष्यकारेण अत्र प्रदीपकारः पूर्वत अस्य प्रत्याख्यानं निवृत्त्यंगे पराजये पराजयेर वर्जनात् इत्युक्तं वर्तते अर्थात् पूर्वत अस्य प्रत्याख्यानं होति निवृत्त्यंगे पराजये पराजयेः वर्तमानात् अत्र तस्य अवधित्वमादाय अपादान संज्ञा भवति फलतः एतस्यापि प्रत्याख्यानं जायते किन्तु अत्रापि पश्यतु तावत् अत्रापि यत् अवधित्वं साध्यते बुद्ध्या व्यवस्थित अत्रापि यः अपायः वर्तते सोपि गौणः अपायः भवति न तु साक्षात् वर्तते बुद्धि परिकल्पितः वर्तते अतः अत्रापि ध्रुपायपादार्थ इति सूत्रस्य प्रवृत्त्यभावात् प्राप्तायाः षष्ठी विभक्तेश्च वारणाय पराजयरसोढः इति सूत्रम् आवश्यकम् येन अत्र अपादानसंज्ञा असोढविषयस्य भवति तदा अध्ययनात् पराजयति इति सूत्रं निष्पद्यते अनया रीत्या एतस्य प्रत्याख्यानं न भवति किन्तु बुद्धिपरिकल्पितम् अपि चेत् अवधित्वं गृह्यते तदा तथा भवितुम् अर्हति बुद्धिपरिकल्पितं यत् अवधित्वं तद्गौणत्वेन अभिमतं साक्षात् अवधित्वं यत्र वर्तते तत् मुख्यत्वेन विगतं यथा पूर्वमुक्तम् आसीत् गौणमुख्ययोः मुख्येकारसम्प्रत्ययः इति रीत्या अत्र मुखे प्रवृत्तिः तस्यात् तत्र बुद्धिपरिकल्पिते अवधौ तस्य पादानसंज्ञा तेन सूत्रेण न भवति इति कृत्वा एतानि सूत्राणि आवश्यकानि इति वक्तुं शक्यते अग्रे सूत्रं वर्तते वारणार्थानाम् ईप्सितः एतस्य सूत्रस्य किं स्वरूपं वर्तते कीदृशं च एतस्य व्याख्यानं तत्र विहितमस्ति काशिकायां तावदुच्यते काशिकायाम् अत्र विचारः भवति वारणार्थानां धातूनां प्रयोगे यः ईप्सितः अर्थः तत् कारकम् अपादानसंज्ञं भवति अर्थात् वारणार्थकः यः धातुः या वारणार्थकः ये धातवः तेषां धातूनां प्रयोगे यः ईप्सितः अर्थः एकः भवति ईप्सितः एकः भवति ईप्सिततमः ईप्सिततमस्य तत्र कर्मसंज्ञा भवति कर्तुरीप्सिततमम् इति सूत्रेण किन्तु ईप्सितार्थः यः वर्तते तस्य कारकस्य अपादानसंज्ञा भवति अनेन सूत्रेण वारण इति पदार्थः कः प्रवृत्तिविघातः वारणम् प्रयोगो भवति यवेभ्यः गाः वारयति अथवा यवेभ्यः
गाह निवर्तयति एव रूपेण अत्र वर्तते। इप्सित इति किम यविभ्यो गाह वारयति क्षेत्रे अत्र क्षेत्रम यद वर्तते तत् ईप्सितम नास्ति इति कृत्वा तस्य अपादान संज्ञा अनेन सूत्रेण विहिति एतादृशः कश्चन सामान्यः विचारः काशिका ग्रंथे समागता। भाष्यकार एतस्य सूत्रस्य प्रत्याख्यानं विदधाति। स कथयति किम् उदाहरणम् एतस्य सूत्रस्य उदाहरणं किम् अस्ति। भाष्यकार अत्र उदाहरणं प्रस्तौति माशेभ्यो गाह वारयति इति उदाहरणम्। अत्र भवेद यस्य माशाः न गावः तस्य मासाः ईप्सिताः स्युः। यस्य तु खलु गावः न माशाः कथं तस्य माशाः ईप्सिताः स्युः इति प्रश्नः भवति। तात्पर्यं किं यद् वस्तु स्वकीयं भवति तदेव ईप्सितं भवति, यच्च परकीयं तत् कथम् ईप्सितं स्यात् इति एतस्य विचारस्य आशय। भवेद् यस्य माशः, यस्य माशः भवेद् न तस्य गावः तस्य माशाः ईप्सिताः स्युः। यस्य माशाः सन्ति तस्य माशाः ईप्सिताः भवन्ति, यस्य च गावः सन्ति तस्य गावः ईप्सिताः भवन्ति, यस्य मासाः सन्ति गावः न सन्ति तत्र माशाः ईप्सिताः स्युः। यस्य तु खलु गावः न माशाः कथं तस्य माशाः ईप्सिताः स्युः इति प्रश्नः अत्र पृष्टः। एतस्मिन् विषये उच्यते तस्यापि माशा एव ईप्सिताः आतश्च ईप्सिताः यत् एभ्यो गाः वारयति। तस्यापि यस्य माशाः न सन्ति गावः सन्ति तस्यापि माशाः ईप्सिताः भवन्ति, तस्य माशाः ईप्सिताः सन्ति। अत्र विषये अय्यटः प्रतिपादयति ईप्सित शब्दः क्रियाशब्दः आश्रियते न तु रूढिशब्दः। अत्र ईप्सित शब्दः क्रियाशब्दः आश्रियते न तु रूढिशब्द आश्रियते। तत्र वारणक्रियया परकीयापि माशाः वारयितुम् इष्टाः भवन्ति। कथम् इष्टाः भवन्ति? मा नशन्नेते इत्येभ्यो असौ गाः वारयति, एतेषां माशाणां नाशौ न भवेत् इति कृत्वा अत्र तादृशः विचारः। तस्यापि माशाः एव ईप्सिताः, अत्र यः एव कारः वर्तते तस्य यत्र प्रयोग तत्र अन्वय नास्ति। तस्यापि माशाः ईप्सिताः तात्पर्य भवति तस्य माशाः ईप्सिताः एव भिन्नक्रमः इत्यस्य तात्पर्यम्। एव कारः भिन्नक्रमः अर्थात् ईप्सिताः एव माशाः, माशाः ईप्सिताः एव इति तात्पर्यम् एतस्य भवति। ईप्सितां नाम आप्तुम् इष्टाः इति तस्य तात्पर्यं जायते। वारणं प्रवृत्तिविघातः स च तद्व्यापारजन्य तत्फलाभावप्रयोजकः भक्षणादि जनकव्यापाराभावानुकूलो व्यापारः क्वचित् तत्र वारणम् उच्यते। क्वचित् व्यापारजन्य तत्फलाभावप्रयोजकः संयोगानुकूलव्यापाराभावानुकूलव्यापारः एवं रूपेण तस्य वारणस्य तत्र स्वरूपं दत्तं वर्तते। अत्र धात्वर्थस्य प्रयोज्य फलाश्रय इति रीत्या अत्र विचारः भवति। नाशाभावरूपफलेन व्याप्तुम् इष्टाः ईप्सिताः इत्यस्य तात्पर्यं वर्तते। नाशाभावरूपफलेन व्याप्तुम् इष्टाः अर्थात् एतेषां माशानां नाशः न भवतु तथा तत्र प्रयत्नः वर्तते। माशेभ्यो गाः वारयति विषये नाशाभावश्च भक्षमाणा भाव पर्यवसन्ना
माषाणाम नाशाभाव कदा स्यात्? यदा तेषां भक्षणम न स्यात्। नाशाभावस्य भक्ष्य भक्षमाणा भाव परिवसन्न तस्य च फलस्य धात्वर्थत्व पर्यन्तं नाग्रह माशनाशे ही सति राजभयम् अधर्मश्च स्यात्। माशनाशे किं भवति? राजभयम्, राजा दंडम दत्यात्। अधर्मश्च यतो हि तत्र यत् सस्यं भवति हरित सस्यं तत्रापि जीवः भवति। तत्र हरित सस्यस्य नाशे यः नाशयति यः नाशयितुं प्रेरयति सः तत्र तस्य नाशजन्यः यः अधर्मः तत् अधर्म भाग भवति। अस्माद्धेतो अत्र अधर्मश्च स्यात्। एवं रीत्या अत्र यस्य माशाः न सन्ति गावा सन्ति तस्यापि माशाः ईप्सिताः एव वर्तन्ते इति कृत्वा तत्रापि तादृशी स्थितिः वर्तते। ई कूपादन्धं वारयति कूपे अपादान संज्ञान प्राप्तो नहि तस्य कूपः ईप्सितः कस्तर्हि अन्धः कूपात् अन्धं वारयति। अत्र कूपात् अन्धं वारयति इत्यत्र ईप्सितः कः वर्तते? अन्धः वर्तते, कूपो वा वर्तते? अत्र कूपे अपादान संज्ञा न भवितुम् अर्हति। कथम्? अन्धः कूपे न पतेत इति कृत्वा कूपात् अन्धं वारयति इति विषये अत्र कूपः ईप्सितः नास्ति, अन्धः ईप्सितः वर्तते। तर्हि अन्धस्य अत्र अपादान संज्ञा स्यात् अन्धशब्दस्य, तत् कूपशब्दस्य। कूपशब्दस्य कथं भवितुम् अर्हति? अत्र भाष्यकारः समादधाति तस्यापि कूप एव ईप्सितः। कथं कूपः ईप्सितः वर्तते? पश्यत्यम् अन्धः कूपं मा प्रापति अथवा यथैव अस्य अन्यत्र अपश्यत् ईप्सा एव कूपे भी। यथा यथैव अर्थात या रीत्या अत्र अंधस्य स अपश्यन् अपि गंतव्यं जिगमिष्यति। यद्यपि स अंधा नैव जानाति यत्र कूपः, तथापि कूप विषये गच्छति तस्य पातः कूपे न स्यात् इति कृत्वा तं वारयति। अत्र अन्धोऽपि यथा ईप्सितः तथैव कूपोऽपि ईप्सितः भवति। यत् कूपे तस्य पातः न स्यात् इति कृत्वा अत्र कूपात् अन्धं वारयति इत्यत्रापि कूपस्य ईप्सितत्वात् अत्र कूपे कूपस्य अपादानसंज्ञा भवति। अन्धः ईप्सिततमः वर्तते, ईप्सितमत्वात् तस्य कर्म संज्ञा भवति कर्तुरीशतम कर्म इति सूत्रेण, फलतः अत्र तस्य अपादान संज्ञा भवति। एवमेव तत्र अग्नेर माणवकं वारयति अत्र माणवके अपादान संज्ञा प्राप्नोति। यतो हि अत्रापि माणवकः ईप्सितः वर्तते, अग्निः अनीप्सितः वर्तते, तत् अग्नेः माणवकं वारयति इत्यत्रापि अत्र अग्नेः ईप्सितत्वाभावात् कथम् एतस्य अपादान संज्ञा स्यात् इति प्रश्नः उच्यते। भवतु, यद्यपि अत्र माणवकम् ईप्सितं वर्तते किन्तु न केवलम् ईप्सितम् अपितु ईप्सिततमं वर्तते, अतः अत्र माणवकस्य प्राप्ता या अनेन सूत्रेण अपादान संज्ञा तस्य बाधिक अत्र कर्मसंज्ञा भविष्यति, फलतः पादान संज्ञां प्रवाद्य ईप्सिततमत्वात् माणवकस्य अत्र कर्मसंज्ञा भवति। सामान्यरूपे ईप्सितम् ईप्सितः यः अग्निः तस्य अपादान संज्ञा भवति अनेन सूत्रेण। अग्नौ अपि तर्हि बाधिका स्यात्, अत्र अग्नौ अपि तर्हि बाधिका स्यात्। तत्रोच्यते तस्मात् वक्तव्यम् कर्मणः यत् ईप्सितम् इति ईप्सितेप्सितम् इति वा,
किम तात्पर्यम्? वारयितुः यत् ईप्सितम् कर्म तस्य यत् ईप्सितम्। तो वारयितः, वारयितः कः? वारयितः भो देवदत्तादि। तस्य ईप्सितम् किम् भवति? माणवकः। अतः तस्य कर्म संज्ञा भवति। किन्तु कर्मणः माणवकस्य ईप्सितम् किम् भवति? अग्नि। अग्निम् स्प्रष्टुम् माणवकः गच्छति, तस्मात् अग्नेः माणवकम् भारयति देवदत्तादि। अतः कर्मणः यत् ईप्सितम् तदपि तद् भवति। तच्च कथं भवति? ईप्सित ईप्सितम्, ईप्सितस्य ईप्सितम् इति ईप्सित ईप्सितम् वर्तते। एवं रूपेण अत्र कश्चन विचारः सञ्जातः। एतस्मिन् विषये समाधानं प्रस्तौति भाष्यकारः। वारणार्थेषु कर्म ग्रहणानर्थक्यं कर्तुरीप्सिततमं कर्मेति वचनात्। अर्थात् वारणार्थकेषु धातुषु विषये कर्मग्रहणम् अनर्थकं वर्तते, यतोहि तेषां कर्मसंज्ञा कर्तुरीप्सितं कर्म इति सूत्रेणैव भवितुमर्हति, फलतः तत्र कर्मग्रहणस्य आवश्यकता नास्ति। वारणार्थेषु कर्मग्रहणम् अनर्थकं, किं कारणं? कर्तुरीप्सितं कर्म इति सूत्रेणैव अत्र कर्म संज्ञा भवति, अतः कर्मसंयोगित्येव सिद्धं, तत्र कर्मग्रहणम् अनर्थकम् इति वर्तते। एतस्य आशयः कः? अनेन ग्रन्थेन भाष्यकारः किं प्रतिपादयितुम् इच्छति? अय्यटः कथयति, प्रकर्ष प्रत्ययोपादानसामर्थ्यात् कर्मसंज्ञायां प्रकर्षः विवक्षते। प्रकर्ष प्रत्ययस्य उपादानसामर्थ्यात् कर्म संज्ञा विषये प्रकर्ष अर्थात अतिशयः ईप्सितः वियोक्षितः भवति। तत्र द्वयोः संज्ञयोः सावकाशयोः, तत्र द्वयोः संज्ञयोः नाम अपादान संज्ञा कर्म संज्ञा इत्यनयोः संज्ञयोः सावकाशयोः, तत्र अपादान संज्ञा यवैभ्यो गां वारयति इत्यत्र अनेन सूत्रेण विहितः स चरितार्थः। देवदत्तः ग्राम गच्छति इत्यादि ईप्सितमत्वमादाय ग्रामस्य कर्मसंज्ञा सञ्जाता। उभयोः संज्ञयोः सावकाशयोः अत्र ईप्सितस्य परत्वात् ईप्सितमस्य कर्मसंज्ञा स्यात्। अन्यत्रानित्रब्धावकाशयोः एकस्मिन् लक्ष्ये उपत्प्रवृत्तिविरोधः तुल्यबलविरोधे परकार्यं स्यात् इति कृत्वा अत्र परकार्यं भवति। एवम् अत्र एतादृशः विचारः कश्चन कृतः वर्तते पय्यटेन। नागेशभट्टः अपि एतस्य विषये प्रकर्ष इति पदमादाय किञ्चित् स्वकीयं मतं प्रस्तौति। किञ्च तन्मतम्? अयं भावः तरवादिः प्रवृत्तिनिमित्तगतप्रकर्षे विधीयते। अतिशायने तौ विष्ठरौ एवमेव तरप्रत्यय विधायकं यत् सूत्रमण तत्र अतिशय विषये भवति। प्रवृत्तिनिमित्तगत प्रकर्षे विधीयते, अत एव प्रकर्ष इत्युक्तं वर्तते। प्रवृत्तिनिमित्तम् अत्र किमस्ति? प्रवृत्तिनिमित्तं चात्र इच्छा, तस्यां स्वतः प्रकर्ष संभवे भी इच्छायां यद्यपि स्वतः प्रकर्षः वर्तते, तथा व्याख्यानात् विशेषणीभूत व्याप्तिगतः स अत्र गृह्यते। अत्र व्याप्ति प्रकर्षः कः भवति? व्याप्ति प्रकर्षः भवति प्रकृतधात्वर्थ प्रधानीभूत व्यापार प्रयोज धात्वर्थ फलीयत्वरूपः, अर्थात प्रकृतधात्वर्थ प्रधानीभूत व्यापार प्रयोज धात्वर्थ फलाश्रयत्वेन उद्देश्य विषयत्व, उद्देश्य विषयता यत्र वर्तते प्रकृतधातु प्रधानित व्यापार फलाश्रयत्वेन धात्वर्थ फलाश्रयत्वेन तत्र तत्रैव प्रकर्षत्वं वर्तते, ईप्सितमत्वं वर्तते। एवं च प्रकृतधातुर् प्रधानीभूत व्यापार प्रयोग धात्वर्थ फलाश्रयत्वं तद्भवति ईप्सितमत्वं। तच्च नाग्नौ तादृशम् ईप्सितमत्वं अग्नौ नास्ति, माणवके विद्यते। अतएव माणवकस्य अत्र कर्म संज्ञा भवति, अग्नेः अपादान संज्ञा भवति। नार्तु कृते कृते ग्रहणात् सिद्धम् एतत् प्रकृत्येते इव ईप्सितता कर्मणा कर्तुराक्षेपणे सिद्धे
पुनः कर्त ग्रहणेन प्रकृतार्थ प्रधानीभूत व्यापार शिव ग्रहणात इति चेतन इति काचन संज्ञा अर्थ कर्त ग्रहणात एतस्य विषये उक्तम तद विषये प्रतिपादयति लघुना तव ग्रहणेन कर्तृत्वस्य प्रत्याख्याने तात्पर्यादित्याहु एतादृशः विचारः अत्र नागेश भट्टेन कथितः वस्तुतः इदमपि सूत्रम् भगवता भाष्यकारेण प्रत्याख्यातं भवति अयमपि योगः शक्यः अवक्तुम् अर्थात् एतदपि सूत्रस्य एतदपि सूत्र प्रत्याख्यातं भवति एतस्य आवश्यकता नास्ति यद्य प्रयोगः माशेभ्यो गाः वारयति इति वर्तते पश्यति अयम् यद् इवा गावः तत्र गच्छन्ति क्षेत्रे ध्रुवः तत्र सस्य विनाशः सस्य विनाशः अधर्मश्चैव राजभयं च ये सस्य विनाशे अधर्मो भवति राजभयं च भवति सबुद्ध्या संप्राप्य निवर्तयति गाः अतः अत्र यवेभ्यः यवक्षेत्र यत्र यवानां भवनं वर्तते तस्मात् क्षेत्रं यत् वर्तते तत् अवधिभूतं भवति तस्मात् अपायस्य अत्र सत्वात् ध्रुपायपादानम् इति सूत्रेणैव तस्य अपादानसंज्ञा स्यात् एतत्सूत्रं तत्र प्रत्याख्यं भवति इत्यपि अत्र उक्तं वर्तते अत्रापि तथैव यद्यपि बुद्धिकृतम् अत्र अवधित्वं ज्ञातुं शक्यते तथापि तत्र गौणमेव स्यात् वस्तुतः यत् ईप्सितं वर्तते भारणार्थानां धातूनां प्रयोगे यत् ईप्सितं तस्यैव अपादानसंज्ञाविधानाय एतत्सूत्रं चरितार्थं भवति अग्रे सूत्रं वर्तते अन्तरधौ येना दर्शनमिच्छति इति सूत्रं वर्तते इति सूत्रस्य तात्पर्यं किमस्ति कीदृशं च व्याख्यानम् एतस्य सूत्रस्य वर्तते एतस्मिन् विषये अत्र काशिकाकारः वक्ति व्यवधानम् अन्तरधि अन्तरधीनां व्यवधानम् यद्यपि अन्तरधि व्यवधानम् अनया रीत्या एतस्य व्याख्यानम् आवश्यक आसीत् किन्तु अत्र व्यवधानम् इति वक्ति व्यवधानम् अन्तरधि अर्थात् अन्तरधि पदार्थस्य अन्तरधि पदस्य अर्थः भवति व्यवधानम् अन्तर्धि निमित्तं येन दर्शनम् आत्मनः इच्छति तो अन्तर्धि निमित्तं येन अदर्शनम् आत्मनः इच्छति तथा भूतं यत् कारकं तत् अपादानसंज्ञं भवति यथा उपाध्यायात् अन्तर्धत्ते उपाध्यायात् निलीयते माम उपाध्यायः द्राक्षीत इति निलीयते एवं रूपेण एतस्य व्याख्यानम् अत्र विहितं वर्तते अत्र एतस्मिन् विषये केवलं सूत्रमेव आदाय एतस्य व्याख्यानं पूर्वं नागेशः विददाति अन्तरधि व्यवधानं यस्य च भावेन अत्र यस्य च भावेन भावलक्षणम् इति सूत्रेण अत्र सप्तमीविभक्तिः येन अदर्शनमिच्छति यत्र येनिति सौत्री तृतीया उभयो प्रयोगाभावेन उभय प्राप्तो इत्यस्य अप्रवृत्ते उभय प्रयोगे एव तत्प्रवृत्ति इति अत्र इति सूत्र अत्र विचारः भवति अन्तर्धि निमित्तकं यत् कर्तृकम् आत्मकर्तृका दर्शनम् इच्छति तद् अपादानम् इति सूत्रस्य अर्थः भवति अर्थात् अन्तर्निमित्तकं यत् कर्तृकम् आत्मकर्मकम् अदर्शनम् इच्छति तत् अपादानं भवति एवं तु यस्मात् अदर्शनम् इच्छति अन्तर्धः अतः मातुः लीयते कृष्णः नत्र मातुः भवति उपाध्यायात् अन्तर्धत्ते अत्र उपाध्यायस्य अत्र भवति एवम् एतादृशः विचारः अत्र सञ्जातः
एतस्य प्रत्याख्यानम अस्ति नवा इत्तावत् विचार्यते। अत्र भाष्यकारः प्रतिपादयति पश्यत्यहं यदि माम उपाध्यायः पश्यति मे ध्रुवं प्रेषणम् उपालम्भुवा सबुद्ध्या संप्राप्य निवर्तते तत्र ध्रुवं पाय पादान इत्येव सिद्धम् अंतर्धौ येना दर्शन इच्छति। अत्रापि भाष्यकार कथयति अयमपि योगः शक्यः अवक्तुम्, अर्थात एतस्यापि सूत्रस्य प्रत्याख्यानम् आवश्यकं वर्तते। उपाध्यायत अंतर्धत्ते इति प्रयोगस्यापि सिद्धि भवितुमर्हति, यतो हि अत्र पश्यति आचार्यः यदि माम उपाध्यायः पश्यति ध्रुवं मे प्रेषणं कुर्यात् अथवा उपालम्भव दद्यात् इति सबुद्ध्या संप्राप्य उपाध्यायात् निवर्तते अस्माद्धेतो अत्र रूपाय पादानम् इति सूत्रेणैव उपाध्यायस्य अत्र अपादान संज्ञा स्यात्। एतत् सूत्रम् अनावश्यकम्, अर्थात् एतत् सूत्रस्य प्रत्याख्यानं क्रियते। अत्र बुद्धिकृतम् एव अवधित्वं स्वीक्रियते, तस्य गौणत्वात् तत्र प्रवृत्तेरभावात् रूपायपादानि सूत्रस्य एतत् सूत्रमपि चरितार्थं यथा कथञ्चित् भवितुमर्हति। एवं रीत्या भूयान् विचारः एते सूत्रेषु विषये भगवता भाष्यकारेण विहितः, समयाभावात् अत्र विरम्यते। श्वः अष्टमी तिथि भविता, अतः परश्वः विचारः भविष्यति आख्यातयोगे इति सूत्रविषये। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।